नारसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेव स्तंभजश्चोग्रलोचनः रौद्रसर्वाद्भुतश्रीमान् योगनन्दस्त्रिविक्रमः हरिः कोलाहलचक्री विजयी जयवर्धनः पञ्चाननः परब्रह्मा च घोरो घोरविक्रमः ज्वलन्मुखो ज्वालामाली महाज्वालो महाप्रभुः निटलाक्षसहस्राक्षो दुर्निरीक्ष्य प्रतापनः महादंश्रायुधप्राज्ञा चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुणभद्रो महाभद्रो बलभद्रः सुभद्रकः कराळो विकराळश्च विकर्ता सर्वकर्तृकः शिंसुमारस्त्रिलोकात्मा ईशः सर्वेश्वरो विभुः भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोक्षरश्चर्वो वनमालीवरप्रदः विश्वम्बरोद्भुतो भव्यः श्रीविष्णुः पुरुषोत्तमः अनघास्त्रो नकास्त्रश्च सूर्यज्योतिःसुरेश्वरः सहस्रबाहुः सर्वज्ञ सर्वसिद्धिप्रदायकः वज्रदंश्रो वज्रनखो महानन्दः परन्तपः सर्वमन्त्रैकरूपश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लभूतोद्ध शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूजश्च भगवान् परमेश्वरः श्रीवत्साङ्कश्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृत् परमात्मा परञ्ज्योतिर्निर्गुणश्चन्द्रुकेसरी परतत्त्वं परन्धाम सच्चिदानन्दविग्रहः लक्ष्मीनृसिंह सर्वात्मा धीरप्रह्लादपालकः इदं श्रीमन्नृसिंहस्य नाम्नामष्टोत्तरं शतं त्रिसंयम्य पठेद्भक्त्या सर्वाभीष्टमवाप्नुयात्। नारसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेव स्तंभजश्चोग्रलोचनः रौद्रसर्वाद्भुतश्रीमान् योगनन्दस्त्रिविक्रमः हरिः कोलाहलचक्री विजयी जयवर्धनः पञ्चाननः परब्रह्मा च घोरो घोरविक्रमः ज्वलन्मुखो ज्वालामाली महाज्वालो महाप्रभुः निटलाक्षसहस्राक्षो दुर्निरीक्ष्य प्रतापनः महादंश्रायुधप्राज्ञा चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुणभद्रो महाभद्रो बलभद्रः सुभद्रकः कराळो विकराळश्च विकर्ता सर्वकर्तृकः शिंसुमारस्त्रिलोकात्मा ईशः सर्वेश्वरो विभुः भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोक्षरश्चर्वो वनमालीवरप्रदः विश्वम्बरोद्भुतो भव्यः श्रीविष्णुः पुरुषोत्तमः अनघास्त्रो नकास्त्रश्च सूर्यज्योतिःसुरेश्वरः सहस्रबाहुः सर्वज्ञ सर्वसिद्धिप्रदायकः वज्रदंश्रो वज्रनखो
महानन्दः परन्तपः सर्वमन्त्रैकरूपश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लभूतोद्ध शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूजश्च भगवान् परमेश्वरः श्रीवत्साङ्कश्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृत् परमात्मा परं ज्योतिर्निर्गुणश्च नृकेसरी परतत्त्वं परं धाम सच्चिदानन्दविग्रहः लक्ष्मी नृसिंह सर्वात्मा धीरप्रह्लादपालकः इदं श्रीमन्नृसिंहस्य नाम्नामष्टोत्तरं शतम् त्रिसंयम्य पठेद्भक्त्या सर्वाभीष्टमवाप्नुयात्। नारसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेव स्तंभजश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगनन्दस्त्रिविक्रमः हरिः कोलाहलचक्री विजयी जयवर्धनः पञ्चाननः परब्रह्मा च घोरो घोरविक्रमः ज्वलन्मुखो ज्वालामाली महाज्वालो महाप्रभुः निटलाक्षसहस्राक्षो दुर्निरीक्ष्य प्रतापनः महादंश्रायुधप्राज्ञा चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुणभद्रो महाभद्रो बलभद्रः सुभद्रकः कराळो विकराळश्च विकर्ता सर्वकर्तृकः शिंसुमारस्त्रिलोकात्मा ईशः सर्वेश्वरो विभुः भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोक्षरः सर्वो वनमालीवरप्रदः विश्वम्बरोद्भुतो भव्यः श्रीविष्णुः पुरुषोत्तमः अनघास्त्रो नकास्त्रश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहुः सर्वज्ञ सर्वसिद्धिप्रदायकः वज्रदंश्रो वज्रनखो महानन्दः परन्तपः सर्वमन्त्रैकरूपश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लभूतोद्ध शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूजश्च भगवान् परमेश्वरः श्रीवत्साङ्कश्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृत् परमात्मा परं ज्योतिर्निर्गुणश्च नृकेसरी परतत्त्वं परं धाम सच्चिदानन्दविग्रहः लक्ष्मी नृसिंह सर्वात्मा धीरप्रह्लादपालकः इदं श्रीमन्नृसिंहस्य नाम्नामष्टोत्तरं शतम् त्रिसंयम्य पठेद्भक्त्या सर्वाभीष्टमवाप्नुयात्। नारसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेव स्तंभजश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगनन्दस्त्रिविक्रमः हरिः कोलाहलचक्री
विजयी जयवर्धनः पञ्चाननः परब्रह्मा च घोरो घोरविक्रमः ज्वलन्मुखो ज्वालामाली महाज्वालो महाप्रभुः निटलाक्षसहस्राक्षो दुर्निरीक्ष्य प्रतापनः महादंश्रायुधप्राज्ञा चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुणभद्रो महाभद्रो बलभद्रः सुभद्रकः कराळो विकराळश्च विकर्ता सर्वकर्तृकः शिंसुमारस्त्रिलोकात्मा ईशः सर्वेश्वरो विभुः भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोक्षरश्चर्वो वनमालीवरप्रदः विश्वम्बरोद्भुतो भव्यः श्रीविष्णुः पुरुषोत्तमः अनघास्त्रो नकास्त्रश्च सूर्यज्योतिःसुरेश्वरः सहस्रबाहुः सर्वज्ञ सर्वसिद्धिप्रदायकः वज्रदंष्ट्रो वज्रनखो महानन्दः परन्तपः सर्वमन्त्रैकरूपश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लभूतोद्ध शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूजश्च भगवान् परमेश्वरः श्रीवत्साङ्कश्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृत् परमात्मा परञ्ज्योतिर्निर्गुणश्च नृकेसरी परतत्त्वं परन्धाम सच्चिदानन्दविग्रहः लक्ष्मीनृसिंह सर्वात्मा धीरप्रह्लादपालकः इदं श्रीमन्नृसिंहस्य नाम्नामष्टोत्तरं शतं त्रिसंयम्य पठेद्भक्त्या सर्वाभीष्टमवाप्नुयात्। नारसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेव स्तम्भजश्चोग्रलोचनः रौद्रः सर्वाद्भुतश्रीमान् योगनन्दस्त्रिविक्रमः हरिः कोलाहलचक्री विजयी जयवर्धनः पञ्चाननः परब्रह्मा च घोरो घोरविक्रमः ज्वलन्मुखो ज्वालामाली महाज्वालो महाप्रभुः निटलाक्षसहस्राक्षो दुर्निरीक्ष्य प्रतापनः महादंश्रायुधप्राज्ञा चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुणभद्रो महाभद्रो बलभद्रः सुभद्रकः कराळो विकराळश्च विकर्ता सर्वकर्तृकः शिंसुमारस्त्रिलोकात्मा ईशः सर्वेश्वरो विभुः भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोक्षरश्चर्वो वनमालीवरप्रदः विश्वम्बरोद्भुतो भव्यः श्रीविष्णुः पुरुषोत्तमः अनघास्त्रो नकास्त्रश्च सूर्यज्योतिःसुरेश्वरः सहस्रबाहुः सर्वज्ञ सर्वसिद्धिप्रदायकः वज्रदंष्ट्रो वज्रनखो महानन्दः परन्तपः सर्वमन्त्रैकरूपश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लभूतोद्ध शरणागतवत्सलः
उदार कीर्ति पुण्यात्मा महात्मा चंड विक्रमः वेदत्रय प्रपूज्यश्च भगवान् परमेश्वरः श्रीवत्सांक श्रीनिवासु जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृत् परमात्मा परं ज्योतिं निर्गुणश्च नृकेसरी परतत्त्वं परं धाम सच्चिदानंद विग्रहः लक्ष्मी नृसिंह सर्वात्मा धीर प्रह्लाद पालकः इदं श्रीमन् नृसिंहस्य नाम्नामष्टोत्तरं शतम् त्रिसंयम्य पठेद्भक्त्या सर्वाभीष्टमवाप्नुयात्।